ॐ वक्रतुण्ड महाकाय सूर्यकोटिसमप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। सरस्वती नमस्तुभ्यं वरदे कामरूपिणी विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा। साक्षात्कृतं दयानन्दं परमार्थस्वरूपिणं तत्त्वज्ञानप्रशास्तारं प्रणतोऽस्मि परं पदम्। वागर्थाविव सम्पृक्तौ वागर्थप्रतिपत्तये जगतः पितरौ वन्दे पार्वती परमेश्वरौ। येनाक्षरसमाम्नायम् अधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। ॐ सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तमाविद्विषावहै। ॐ शान्तिः शान्तिः शान्तिः। अल्पाक्षरम् असन्दिग्धम् अल्पाक्षरम् असन्दिग्धम् अरवत् विश्वतो मुखम् सारवत् विश्वतो मुखम् अस्तोभम् अनवद्यं च अस्तोभम् अनवद्यं च सूत्रं सूत्रविदो विदुः। सूत्रं सूत्रविदो विदुः। ऐउन् ऐउन् ऋलृक् ऋलुक् एओङ् एओङ् ऐ औच् ऐ औच् हयवरट् हयवरट् लन् लन् न्यामाननम् ञमाङणनम् है जभै खढधश् घडधश् जबगडदश् जबगडदश् खफछठथ चठतौ खफ छठथ छटथौ चै कफै शशसर् शशसर् हल् हल् इति माहेश्वराणि सूत्राणि इति माहेश्वराणि सूत्राणि अकुहविसर्जनीयानां कण्ठः अकुहविसर्जनीयानां कण्ठः इचुयशानां तालु इचुयशानां तालु ऋतुरशानां मूर्धा ऋटुरषाणां मूर्धा ऋतुलसानां दन्ताः ऋतुलसानां दन्ताः उपध्मानीयानाम् ओष्ठौ उपद्मानीयानाम् ओष्ठौ न्यामाङ्गणानां नासिका च न्यामाङ्गणनानां नासिका च एदैतो कण्ठतालु एदैतोः कण्ठतालु ओधौ तोगो कण्ठ ओष्ठम् ओदौतोः कण्ठ ओष्ठम् कारस्य दन्त ओष्ठम्
वकारस्य दन्त ओष्ठम् ह्वामूलीयस्य जिह्वामूल्यम् जिह्वामूलीयस्य जिह्वामूल्यम् नासिका अनुस्वारस्य नासिका अनुस्वारस्य रामो राजमनिः सदा विजयते रामं रमेशं भजे रामो राजमणिः राजमणिः सदा सदा विजयते विजयते रामं रामं रमेशं भजे। भजे रामेणाभिहता निशाचरचमूः रामाय तस्मै नमः रामेणाभिहता निशाचरचमूः रामाय तस्मै नमः रामान्नास्ति परायणं परतरं रामस्य दासोऽस्म्यहम् रामान्नास्ति परायणं परतरं रामस्य दासोऽस्म्यहम् रामे चित्तलयः सदा भवतु मे भो राम मामुद्धर रामे चित्तलया सदा भवतु मे भो राम मामुद्धर संहितैकपदे नित्या नित्या धातुपसर्गयोः नित्या समासे वाक्ये तु सा विवक्षाम् अपेक्षते संहितैकपदे नित्या नित्या धातुपसर्गयोः नित्या समासे वाक्ये तु सा विवक्षामपक्षते अपेक्षते धातुपसर्गयो धातु प्लस उपसर्गा धातु प्लस उकारा प्लस उकारा कः संधि सवर्ण दीर्घ संधि सवर्ण दीर्घ संधि पूर्वोपरयोगस्थाने सवर्ण दीर्घादेशः भवति धातुपसर्गयोः धातुः च उपसर्गः च धातुपसर्गौ तयोः नित्या भवति का संहिता संहिता इत्युक्ते संधिः इत्यर्थः संधिकार्यं परसन्निकर्षः संहिता इति सम्यक् इतः पर्यन्तम् अस्माभिः अच्सन्धिविषये सूत्राणि दृष्टानि गतवर्गे प्रकृतिभावः अपि दृष्टं प्लुतप्रकृतिभावः प्रगृह्यप्रकृतिभावः दृष्टम् इदानीं व्यञ्जनसन्धिविषये पश्यामः वयं जानीमः एव व्यञ्जनसन्धिः कः इति सूत्रानुसारं पश्यामः तदपि पश्यति एव चिन्तयामि पश्यति एव किल मया लिखितं तत्र ह्यः वाचि व्यञ्जनसन्धिः अपि दृश्यते एव पूर्वम् अस्ति सर्वं संस्कृते एव अस्ति अत्र किल आं जी पश्यति खर् परे शर् एकवारं पठामः भवती पठतु शाम्भवीजी भवती आम् पठतु अनन्तरं कौसल्या अपि आं जी एकनिमिषं रूल्स् रिलेटेड् टु व्यञ्जन व्यञ्जन संधि कार्यं तथा विसर्गस्यापि विषये कृपया पश्यतु अत्र the rules given below have to be followed the same order bearing exceptions किमर्थं rules have to be followed because the another rule is continuation of the before rule न पूर्वत्र असिद्धम् इति अस्ति 8.2 पश्यतु 8.2 अष्टम अध्याये द्वितीयपादौ त्रिपादौ अस्ति किल त्रिपाद्यां यानि सूत्राणि वर्तन्ते तानि सपादसप्ताध्यायी तत्र वर्तमानानां सूत्राणां दृष्ट्या सिद्धः एव इति तत्कारणात्
अत्र सूत्रं क्रमेण किं करणीयं क्रमेण सूत्रस्य प्रयोजनं करणीयम् उपयोगं करणीयम् 8 to 66 प्रथमं पश्यतु अनन्तरं 8 to 67 8 to 1 on 8 to 1 8 to 2 8 to 3 8 to 4 तद्वत् 8 to 66 अनन्तरं 8 to 67 8 to 68 इति यदि किमपि सूत्रस्य प्रसक्तिः अस्ति चेत् तस्य प्रयोगं करणीयम् इत्यर्थः तदेव अर्थः अतः rules given below have to be followed the same sequential order barring exceptions अपवादं वर्जयित्वा अधोदत्तानि सूत्राणि क्रमेण किं करणीयं प्रयोक्तव्यानि इति अपवादं वर्जयित्वा barring exceptions अधोदत्तानि सूत्राणि क्रमेण प्रयोक्तव्यानि पश्यतु अत्र सम्भवति भवती पठतु पदान्तसकारस्य 8 9 अनन्तरं 10 11 अत्र 12 पश्यतु पठतु सर पदान्तसकारस्य स्थाने रु आदेशः भवति सूत्रं किं ससजुषो अत्र पूर्वं मया उक्तं सजुष इति षकारान्त शब्दः अस्ति तस्मिन् चिन्ता मास्तु केवलं स इति तस्य एव चर्चा भवति इदानीं न सजुष शब्दस्य स इत्युक्ते किं पदान्ते अत्र पदान्ते इति अनुवृत्ति आगच्छति पदान्त इति अनुवृत्तिः अस्ति पदान्ते स्थितस्य सकारस्य कुत्र अस्ति पदान्ते सकारः पश्यतु राम प्लस सु प्रत्ययं योजयित्वा सु इति किं सुबन्तप्रत्यय किल प्रथमा विभक्ति एकवचन प्रत्यय सुबन्त रामस् इति राम प्लस सु इत्युक्ते उ इत् भवति तस्य लोपः भूत्वा केवलं सकारः एव अवशिष्यते तत्र रामस् इति पदं सिद्ध्यति अत्र सकारः तु पदान्ते अस्ति इदानीं सूत्रं पश्यतु पदान्ते स्थितस्य कस्य सकारस्य स्थाने किं भवति रु आदेशः भवति रु इत्युक्ते किं तत्रापि उकारः इत् भवति अतः किमस्ति रामर् अस्ति किल रु आदेशः भवति रामर् अस्ति एतदेव रामर् अत्र विसर्गः नास्ति केवलं रामरु विसर्गः भवति कदा भवति कर अवसानयोः इति सूत्रमस्ति किल कर अवसानयोः यदि कर वर्णे परे अथवा अवसाने परे एव भवति अत्र केवलं 8 to 66 सूत्रस्य एव प्रयोगं कृतम् अनन्तरं 8 to 66 अनन्तरं पश्यतु 83 षष्ठम अध्याये तृतीय पादौ अस्ति पञ्चदश सूत्रमस्ति 83 15 तत् सूत्रस्य प्रसक्तिः भवति चेत् रेपस्य स्थाने विसर्ग आदेशः भवति तत्तु अनन्तरं तत्र आगच्छति इदानीं न 8 to 66 अप्लिकेशन् कृत्वा अनन्तरं पश्यतु अत्र केवलं रामर् एव रेपस्य स्थाने विसर्गः भवति कदा भवति 83 15 सूत्रमस्ति किल सूत्रानन्तरं सूत्रम् आगच्छति पश्यतु अत्र अवसानस्थाने रेपः भवति चेत् तत्र विसर्गः भवति अवसाने अथवा खर् परे अवसाने अथवा खर् परे रेपस्य स्थाने विसर्गादेशः भवति तत्तु 8315 सूत्राणु द्वारा 8315 कुतः अस्ति पूर्वं वा परं वा 8 to 66 दृष्ट्या पूर्वमस्ति वा परमस्ति वा परमस्ति अतः पश्यतु अनन्तरं 8 to 66 कृत्वा
एतत् न आवश्यकम् इदानीं अनन्तरं भवती कौशलजी भवती पठतु 13 आं जि 12 13 पठतु रेफस्य स्थाने विसर्जनीयः आदेशः भवति खर् अवसानयोः कर परयोः अवसानयोः कर अवसानयोः एव कर अवसानयोः परयोः सूत्रसङ्ख्या का 8315 8315 8266 द्वारा रेपः अस्ति पदान्ते रेपः अस्ति अनन्तरं किं भवति 8266 सूत्रस्य प्रसक्तिः भवति चेत् किं भवति रेपस्य स्थाने किं भवति विसर्गादेशः भवति किल विसर्गादेशः भवति कदा भवति खर् अवसानयोः अत्र पश्यतु रामर् प्लस् खादति रामः खादति तद्वदेव अत्र अन्य उदाहरणमपि पश्यतु अत्र रामर् पदान्ते किमस्ति रेपः अस्ति रेपस्य स्थाने किं भवति विसर्गादेशः भवति रेपस्य स्थाने विसर्गादेशः भवति रामर् प्लस् खादति तत्र तु रेपः अस्ति किन्तु न अवसानं किमर्थं न अवसानं नास्ति ककारः इति पदमपि अनन्तरम् अस्ति किल अत्र अवसानः नास्ति किन्तु खर् वर्णः अस्ति तत्कारणात् रेपस्य स्थाने विसर्गादेशः भवति किन्तु अस्मिन् उदाहरणे द्वितीय उदाहरणे एतत्तु प्रथम उदाहरणं रामर् प्लस् खादति अनन्तरं द्वितीय उदाहरणं अवसान उदाहरणं रामर् प्लस् रामर् केवलं रामर् एव रामर् रामः इति भवति रामर् इति पदान्ते रेपः अस्ति अनन्तरं किमपि नास्ति केवलम् अवसानः एव अवसानः इत्युक्ते किं विरामः किमपि नास्ति तदेव अवसानः इत्युक्ते पास् गैप् इंटरवेंशन स्पेस् रेपस्य स्थाने विसर्गादेशः भवति तद्वदेव पुनर् खादति अत्र मया द्वे उदाहरणे अत्र दत्ते पश्यतु रु इति पदान्ते स्थितस्य सकारस्य रु आदेशः तस्य उदाहरणमस्ति रामर् प्लस् खादति रामः खादति अथवा रामर् रामः इति अनन्तरं पश्यतु रेप केवलं रेप एव पुनर् प्लस् खादति पुनर् इति अव्ययपदम् अस्ति अन्ते रेपः अस्ति रेपस्य स्थाने खर् अथवा अवसानयोः विसर्गादेशः भवति पुनः खादति इति तयोः मध्ये भेदः अस्ति रु इति अस्ति रु इति तस्य रु इति जी अहं प्रयत्नं करोमि करोतु प्रथम उदाहरणात् रु आदेशः परन्तु द्वितीय उदाहरणात् रेपः स्वयं तत् पदात् स्वयमेव धरन् अस्ति इति कारणात् पुनः खादति इति भवितुं शक्यते वा पुनर् खादति अत्र अव्ययपदे रेप अस्ति किल अत्र रु अस्ति तयोः मध्ये भेदः अस्ति वा नास्ति वा अस्ति जी अस्ति तयोः मध्ये भेदः अस्ति किमपि रेपः भवति चेत् किमपि रेपस्य परे खर् वर्णः अथवा अवसानमस्ति चेत् विसर्गादेशः भवति तदेव अस्मिन् अस्य सूत्रस्य अर्थः करवसानयोः विसर्जनीयः इति अत्र पश्यतु करवसानयोः सूत्रं पश्यामः इदानीं
सूत्रपाठम् 8 to 66 स सजुषो रुः अस्ति किल पश्यति आं जी आं जी रुः इत्युक्ते रुः इति अत्र रुः इत्युक्ते किम् आदेशः सम्यक् आदेशः स्थानि सजुषो सजुषो न आवश्यकम् इदानीं केवलं स सकारः स इत्युक्ते सकारः सः रुः सः इत्युक्ते सः इति षष्ठी विभक्ति प्रातिपदिकं तु सकारः एव यथा मधुरशब्दः भवति तद्वत् सः स्थाने रुः आदेशः भवति कस्य सः पदान्ते स्थितस्य सकारः स्थाने रुः आदेशः भवति रुः इत्युक्ते तस्य कंटेंट किम् विसर्गः न न न कंटेंट उ इत् वर्णं किं लोपः भवति अनन्तरं किम् अवशिष्यते रेपः एव अवशिष्यते किल रेप तस्य रेपस्य किं भवति पुनः तस्य स्थाने विसर्गादेशः कदा भवति पश्यतु 8-3-15 तृतीयपादौ 8-3-15 करवसानयोगः इति सूत्रम् अस्ति तस्य प्रसक्तिः भवति अनन्तरं खर् अवसानयोगो विसर्जनीयः अस्मिन् सूत्रे कर अवसानयोगो इति पदस्य का विभक्तिः विसर्जनीयः इति पदस्य का विभक्तिः वदतु जी पुनः एकवारं कर अवसानयोगः अस्ति किल 8-3-15 आं जी कर अवसानयोगो तथा विसर्जनीयः इति रेफ अनन्तरं खर् अस्ति चेत् विभक्तिः का तदेव विभक्ति प्रश्नः कर् अवसानयोः द्विवचनं सम्यक् का विभक्तिः विभक्ति षष्ठी विभक्ति नास्ति सप्तमी सम्यक् सप्तमी किमर्थं षष्ठी विभक्तिः न भवति वदतु सूत्रार्थं जानाति चेत् षष्ठी विभक्तिः इति न वदति सूत्रार्थं सम्यक् जानाति चेत् सूत्रं जानाति एव सूत्रं किं वदति इति किं वदति सूत्रं विसर्जनीयः आदेशः भवति इति कारणात् प्रथमा विभक्ति जी सम्यक् विसर्जनीयः आदेशः भवति कस्मिन् स्थाने रेफः स्थाने रेपः अतः रेपः किम् अत्र रु स्थानि किल स्थानिनः का विभक्तिः भवति षष्ठी विभक्ति अवगच्छति इदानीं स्थानिनः एव षष्ठी विभक्तिः भवति आदेशस्य प्रथमा विभक्तिः भवति यदि तर्हि करवसानयोः का विभक्तिः सप्तमी विभक्ति द्विवचनं यदि खर् परे तत्कारणात् एव परे इति वदामि खर् परे अवसाने परे करवसानयोगो परयोगो अंडरस्टैंड आं जी रेपस्य विसर्जनीयः आदेशः भवति 8-3-15 8-2-66 द्वारा रू जन्म भवति अनन्तरं रू इत्युक्ते केवलं रेपः एव अनन्तरं रेपस्य स्थाने विसर्गादेशः भवति किन्तु एतत् सूत्रं करवसानयोः विसर्जनीयः किमपि रेपः भवतु किमपि रेपस्य स्थाने विसर्गादेशः भवति यदि कर् परे अथवा अवसाने परे एतत् ज्ञातव्यं सम्यक् तत्कारणात् एव द्वे उदाहरणे दत्ते मया किमपि रेपः भवतु रु इति अस्यापि रेपः एव रेपः इति अव्ययस्य रेपः अपि केवलं रेपः एव किमपि रेपः भवतु यदि रेपस्य परे कर् अस्ति चेत् अथवा अवसानमस्ति चेत् किं भवति विसर्गादेशः भवति अवगच्छति तदेव अस्ति इदानीं भवती
एतत् जानाति एव रेपस्य स्थाने विसर्जनीय आदेशः भवति इति सूत्रार्थः किन्तु सूत्रं पश्यतु करावसानयोगो सप्तमी विभक्ति द्विवचनं सम्यक् विसर्जनीयः प्रथमा विभक्ति एकवचनम् अत्र सम्पूर्णतया सूत्र ज्ञानं सूत्रेण न भवति किमर्थम् अत्र आदेशः कः इति न स्पष्टम् अत्र न दत्तं किल कुत्र अस्ति आदेशः सारी स्थानी आदेशः अस्ति सारी आदेशः अस्ति एव स्थानी कुत्र अस्ति स्थानी अत्र नास्ति स्थानी वदतु स्थानी रेपः स्थानी तु रेपस्य स्थाने रेपः इति का विभक्ति भवति स्थानिनः षष्ठी विभक्ति रः एव भवति किल अनुवृत्तिरूपेण आगच्छति वा अनुवृत्तिरूपेण आगच्छति सम्यक् अनुवृत्तिरूपेण आगच्छति इदानीं रेपः का विभक्ति भवति षष्ठी विभक्ति एकवचनं यदि रः षष्ठी विभक्ति एकवचनं चेत् प्रातिपदिकं किं भवति रेपः प्रातिपदिकं केवलं रेपः एव केवलं रेपः यथा मरुत् शब्दस्य तकार मरुत् अस्ति किल तद्वत् इदानीं सूत्रपाठं पश्यतु कुत्र रः अस्ति कुत्र रः अस्ति अनुवृत्तिरूपेण आगच्छति अस्मिन् सूत्रे कस्मात् सूत्रात् कस्मात् सूत्रात् आगच्छति पूर्वसूत्रं किमस्ति 8315 करवसानयोग विसर्जनीयः पूर्वसूत्रं रोरि अत्र रो पश्यतु रो इत्युक्ते किं रहरि तदेव अनुवृत्तिरूपेण आगच्छति आं जि आगत्य किं भवति सूत्रं पूर्णतया भवति इदानीं रः षष्ठी विभक्ति एकवचनं रः स्थाने विसर्जनीयः आदेशः कदा करवसानयोगो अवगच्छति इदानीं 8266 अनन्तरं 8315 करणीयम् एतावदेव तदेव अत्र लिखितम् अपवादं वर्जयित्वा अधो दत्तानि सूत्राणि किं करणीयं क्रमेण प्रयोक्तव्यानि इति 8266 then 8315 अनन्तरं पश्यतु विसर्गस्य इदानीं विसर्गस्य जन्म अभवत् अनन्तरं किम् अभवत् विसर्जनीयस्य सः किमर्थः सूत्रार्थः यदि ज्ञातुमिच्छति चेत् के अनुवृत्तयः इति प्रथमं ज्ञातव्यः के अनुवृत्तिरूपेण आगच्छति इति प्रथमं ज्ञातव्यम् अनन्तरम् एव सम्पूर्णसूत्रार्थं ज्ञातुं शक्यते विसर्जनीयस्य सः विसर्जनीयस्य इति सूत्रस्य का विभक्तिः विसर्जनीयस्य पदस्य षष्ठी विभक्ति एकवचनं षष्ठी विभक्तिः किल षष्ठी विभक्तेः कारणात् तस्य किं स्थानी इदानीं जानीमः विसर्गः एव स्थानी सम्यक् विसर्गस्य जन्म पूर्वसूत्रात् अभवत् विसर्गस्य तस्मिन् स्थाने कस्य आदेशः भवति सः कथं जानीमः वयं सकारः आदेशः इति कथं जानीमः प्रथमा विभक्तिः किल प्रथमा विभक्तौ अस्ति अतः वयं जानीमः सः एव आदेशः इति किल विसर्गस्य स्थाने सः इत्युक्ते सकारः सः इत्युक्ते केवलं सकारः एव सकारस्य आदेशः कदा आदेशः भवति कर्परे तस्मिन् निमित्ते कर्परे विसर्गस्य स्थाने कर्परे सकार आदेशः यथा उदाहरणं पश्यतु रामः प्लस् चलति किं भवति विसर्गस्य स्थाने सकारः आदेशः भवति विसर्गस्य स्थाने सकारस्य आदेशं कृत्वा रामस् चलति इति रूपं भवति रामस् चलति इति अत्र पश्यतु सूत्रसंख्या का 8334 सूत्रं पश्यतु इदानीं 8334 विसर्जनीयस्य अस्ति किल विसर्जनीयस्य सः एव स्थानी तस्मिन् स्थाने सकारस्य आदेशः भवति कदा भवति
कर्परे कर् कुत्र अस्ति अनुवृत्तिरूपेण कुत्र अस्ति पूर्वसूत्रे नास्ति पूर्वे नास्ति एव किन्तु अत्र अस्ति कुत्र 8315 कर् अवसानयोः परे विसर्जनीयः अस्मिन् सूत्रे कर् अस्ति किल आम् जी तदेव मण्डूकप्लुत गति इति अनुवृत्तिः अस्ति किल तद्वारा अनुवृत्तिरूपेण अत्र आगच्छति विसर्जनीयस्य सः आदेशः भवति तर्हि सकारः आदेशः भवति खरि परे एतावदेव ज्ञातव्यं सूत्रं कर् खरि परे विसर्गस्य स्थाने सकारः आदेशः भवति आदेशं कृत्वा उदाहरणं पश्यतु रामः प्लस् चलति रामश्चलति भवति किल 8330 आम् जी क्रम अत्र क्रमं पश्यतु 8266 अनन्तरं 8315 अनन्तरं 8334 इति सूत्रस्य प्रयोगं कृत्वा रामश्चरति अत्र विसर्गस्य स्थाने किम् अभवत् सकारः अभवत् किल आम् जी एत सकारः तु 8334 सूत्रस्य प्रयोगं कृत्वा अभवत् किन्तु सकारः 8315 सूत्रानुदृष्ट्या सिद्धं वा असिद्धं वा सिद्धमेव जी सिद्धम् असिद्धम् 8315 cannot see sakara 8315 previous sutram cannot see the result of the succeeding sutram that is what main karma is right yes sir otherwise what is it why we call tripadi understand astu परसूत्रस्य कार्यं पूर्वसूत्र दृष्ट्या न सिद्धं नास्ति एव तद्वदेव पश्यतु अत्र रामः उदाहरणं रामर् खादति रामः अत्र विसर्गः अस्ति किल 8266 सूत्रम् अस्ति तद्दृष्ट्या अस्ति वा नास्ति वा विसर्गः नास्ति जी रामर् एव केवलं रामर् एव अस्ति परसूत्र कृपया एतद् स्मर्तव्यं परसूत्रकार्यं पूर्वसूत्रदृष्ट्या नास्ति एव असिद्धम् एव इति अनन्तरं पश्यतु 8334 सूत्रस्य अत्र प्रयोगं कृत्वा रामश्चरति इति भवति अनन्तरम् इदानीं पश्यतु 8335 शर्परे विसर्जनीयः विसर्जनीयः इति पदस्य का विभक्तिः प्रथमा विभक्तिः कारणात् सः एव आदेशः आम् जी अत्र आदेशः अस्ति किन्तु स्थानि कुत्र अस्ति स्थानि अत्र नास्ति पश्यतु सूत्रं पश्यतु शर्परे विसर्जनीयः अत्र स्थानि तु नास्ति शर्परे 35 शर्परे विसर्जनीयः किन्तु विसर्जनीयस्य इति पूर्वसूत्रे अस्ति किल आम् जी अनुवृत्तिरूपेण अत्र आगच्छति अस्मिन् सूत्रे विसर्जनीयस्य स्थाने पुनः विसर्जनीयः आदेशः भवति कदा भवति शर्परे शर्परे खर् अपि अत्र अनुवृत्तिरूपेण आगच्छति कस्मात् सूत्रात् 15 सूत्रात् अनुवृत्तिरूपेण अत्र आगच्छति शर्परे खरि विसर्जनीयस्य स्थाने विसर्गः आदेशः भवति विसर्जनीय पूर्वं विसर्गः एव आसीत् अनन्तरं विसर्जनस्य एव आदेशः भवति किमर्थं वयं जानीमः एव किमर्थं पूर्वं दृष्टमेव विसर्गस्य स्थाने विसर्ग आदेशः भवति किमर्थं विसर्गस्य स्थाने विसर्ग आदेशः भवति कोऽपि वक्तुं शक्यते खर्परे शर् सम्यक् किमर्थं विसर्गस्य स्थाने विसर्ग आदेशः शर्परे खरि खर् अस्ति अनन्तरं शर् अस्ति चेत् विसर्गस्य स्थाने विसर्ग आदेशः भवति तदेव सूत्रार्थः जानीमः एव पूर्वं दृष्टमेव मम प्रश्नः तु किमर्थं विसर्गस्य स्थाने विसर्ग आदेशः भवति अत्र सूत्रस्य प्रयोजनं किम् जी तत्र क्ष परवर्णः अस्ति इति कारणेन तद् तु संयुक्त
अत्र क्ष अस्ति किल क्ष इत्युक्ते किं ककारः संयुक्त संयुक्त षकारः संयुक्त व्यञ्जनम् व्यञ्जनम् इति कारणेन तत्र ककारः षकारः अस्ति वर्णद्वयम् अस्ति मिलित्वा अत्र तर्हि पूर्वं ककारः एव अस्ति इति कारणेन पूर्वं विसर्गः एव भवति तत्र कोऽपि किमपि परिवर्तनं न भवति ककारः अस्ति किल प्रथमवर्णः आं जी यदि ककारः अस्ति चेत् विसर्गस्य किं भवति जिह्वामूलीयं भवति सम्यक् तदेव उत्तरं यदि ककारः अनन्तरम् आगच्छति तत् सूत्रमपि कफ् पौच इति पूर्वमेव दृष्टं तकारः अस्ति चेत् किम् अभवत् विसर्गस्य स्थाने विकल्पेन जिह्वामूलीय आदेशः भवितुं शक्यते वा भवति वा आं जी तत् कारणात् एव तत् न करणीयं यदि खर् परे शर् परे खर् अस्ति चेत् विसर्गस्य स्थाने सदा विसर्गः एव आदेशः भवति कदापि तस्य परिवर्तनं न भवति तत्कारणात् शर् परे खर् वा खर् परे शर् वा जी शर् परे खर् अस्तु जी प्रथमवर्णः तु खर् खर् परे खर् इति प्रथमवर्णः अनन्तरं शर् वर्णः अस्ति अत्र शर् परे इति बहुव्रीहिसमासः शर् परे खरि शर् वर्णः परः अस्ति कस्मात् परः खर् वर्णात् परः अस्ति इति अर्थः खर् वर्णः शर् वर्णः खर् वर्णात् परः अस्ति शर् परः यस्मात् सः शर् परे इति खर् अवगच्छन्ति शर् परे इति खरि इत्यस्य पदस्य विशेषणं खरि इति अस्ति सप्तमी परे अपि सप्तमी पश्यतु अत्र लिखामि खर् अस्ति कस्य खर् शर् शर् पर खर् शर् परः खर् इत्युक्ते शरः परः भवति कस्मात् परः करात् कर् वर्णात् परः भवति कर् इति पदस्य विशेषणम् अस्ति कर् विशेष्य शर् परः विशेषणम् अत्र करि इति सप्तमी विभक्ति भवति चेत् परः अपि परे इति भवति एव शर् परे कर् अवगच्छति आं जी कर् followed by shar please note कर् followed by shar शर् परे खर् इत्युक्ते खर् followed by शर् विसर्गात् अनन्तरं विसर्गात् परं खर् अस्ति खर् वर्णात् अनन्तरं शर् अस्ति इति ज्ञातव्यं शर् परे खर् शर् परे खर् अस्ति चेत् विसर्जनीयस्य स्थाने किं भवति विसर्जनीयः आदेशः भवति विसर्जनीयस्य कदापि अत्र ककारः इति अस्ति किल तत्कारणात् जिह्वामूल्यः अथवा उपद्मानः इति कोऽपि वर्णानाम् आदेशः मा भूत् इति कारणात् विसर्गस्य स्थाने विसर्गः इति अत्र तदेव अत्र अस्य सूत्रस्य नियमः अस्तु जी उदाहरणं पश्यतु सुखिनः क्षत्रियाः ऋषयः क्षीणकल्मषाः इति एतत् सर्वं पूर्वे एव दृष्टं किल शर् परे खर् एतदेव ज्ञातव्यम् अत्र विसर्जनीयः अस्ति विसर्जनीयस्य इति स्थानि तु अनुवृत्तिरूपेण आगच्छति कर् अपि अनुवृत्तिरूपेण कस्मात् सूत्रात् 8315 कृपया लिखतु विसर्जनीयस्य इति पदं पूर्वसूत्रात् आगच्छति अनुवृत्तिरूपेण करि इति पदं 8315 सूत्रात् आगच्छति अनुवृत्तिरूपेण मण्डूकप्लुत गति इति पूर्वं दृष्टमेव तदपि एकविध अनुवृत्तिः नदीप्रवाहवत् भवति अनुवृत्तिः अथवा मण्डूकप्लुतगतिवत् भवति अत्र मण्डूकप्लुतगतिवत् 8315 सूत्रात्
करी इति पदम् अनुवृत्तिरूपेण आगच्छति शर्परे करी इति करी अपि सप्तमी विभक्ति शर्परे अपि सप्तमी विभक्ति शर्परे अतः करी इति पदस्य विशेषणमस्ति Please note, you have to note curry. How does the word curry come? From where does the word curry come? I explained, but you have to write it for your understanding. Anantaram pashyatu. 8.3.36. Sutrapatam pashyatu. Vashari. Bhavati vadatu. Kopi. Kimapi. Kopi vadatu. Vashari iti sutrasya artah kim? वा इति ऑप्शनल इति विकल्पः सम्यक् विकल्पः शरि इति शर् तस्य सप्तमी विभक्ति कस्मात् परः शर् भवितव्यः कर् परे शरि न न न तत् कोऽपि अत्र किमपि नास्ति कर् इति अत्र अनुवृत्तिरूपेण आगच्छति केवलं वा शरि एव शर् वर्णे परे किं भवति कस्मात् शर् वर्णे परे कस्य स्थानिनः स्थाने विसर्गस्य विसर्जनीयस्य वा शरि विसर्जनीयस्य इति विसर्जनीयस्य स्थाने कस्य आदेशः भवति विकल्पेन शरि परे विसर्जनीयः आदेशः सम्यक् तदेव सूत्र पूर्वतनवृत्तिसूत्रम् अनुवृत्तिरूपेण विसर्जनीयः आगच्छति 8.3.34 सूत्रा विसर्जनीयस्य पदम् अनुवृत्तिरूपेण आगच्छति 35 द्वारा विसर्जनीयः इति विसर्जनीयस्य विसर्जनीयः आदेशः भवति अवश्यं भवति वा विकल्पेन भवति वा विकल्पेन भवति तत्र वा इति पदं सूत्रे अस्ति इति कारणेन शरि इति सप्तमी विभक्ति विसर्जनीयस्य इति षष्ठी विभक्ति विसर्जनीयः प्रथमा विभक्ति आदेशः स्थानिनः स्थाने आदेशः विसर्जनीयः विकल्पेन भवति वा इति अत्र पश्यतु विसर्जनीयस्य कस्मात् सूत्रात् लेखनीयं कस्मात् सूत्रात् इति 34th सूत्रात् विसर्जनीयः 35th सूत्रात् विसर्जनीयः इदानीं स्वयमेव वृत्तिं लिखितुं शक्यते किल विसर्गस्य स्थाने शर्परे किं भवति विसर्जनीयः आदेशः भवति विकल्पेन विसर्जनीयस्य स्थाने मया अत्र एकनिमिषं वाशरी सूत्रसंज्ञा 8.3.35 विसर्गस्य विसर्जनीयस्य स्थाने विकल्पेन विसर्गादेशः भवति शर्वर्णे परे विसर्ग अत्र न सकारः क्षम्यतां विसर्गादेश विसर्जनीय स्थाने विसर्ग आदेशः भवति विकल्पेन यदि विसर्गस्य आदेशः न भवति चेत् किं भवति विकल्पेन विसर्गादेशः भवति विसर्जनीयस्य स्थाने नो चेत् किं भवति किमपि न भवति किमपि न भवति शर् वर्णः तु खर् एव किल खर् प्रत्याहार एव अस्ति किल शर् वर्णः खर् वर्णे परे किं भवति पूर्वं पश्यतु खर् वर्णे परे किं भवति विसर्गः आदेशः भवति विसर्गः तु पूर्वमेव अस्ति विकल्पेन खर् वर्णे परे किं भवति विसर्गस्य स्थाने खर् परे किं भवति सकारादेशः भवति सकारः आदेशः भवति विसर्गस्य स्थाने विसर्गः विकल्पेन आदेशः भवति इति सूत्रार्थः विकल्पेन यदि विसर्गादेशः न भवति चेत् किं भवति सकारादेशः भवति सकारादेशः भवति विकल्पेन यदि विसर्गादेशः न यदि विसर्गस्य आदेशः न भवति चेत् किं भवति सकारादेशः भवति इत्यर्थः अंडरस्टैंड यस जी खर् वर्णे परे रेपस्य विसर्गादेशः भवति खर् वर्णे परे रेपस्य सकारादेशः भवति अत्र शर् इति शर् तु खर् प्रत्याहारे एव अस्ति तत्कारणात् विसर्गस्य स्थाने सकारादेशः भवति
विसर्गस्य विसर्गादेशः विकल्पेन भवति। यदि विसर्गादेशः न भवति चेत् सकारादेशः भवति। कस्मात् कथं भवति? केन सूत्रेण भवति? 8334 सूत्रस्य प्रसक्तिः भवति। यदि 8335 सूत्रस्य प्रसक्तिः न भवति चेत् 8334 सूत्रस्य प्रसक्तिः भवति। अवगच्छति? आम जी। वेस्टर्न कौसल्या शाम्भवी। आम जी। यदि 8336 सूत्रस्य प्रयोजनम् उपयोगं न करोति चेत् 8334 सूत्रस्य प्रसक्तिः भवति। 8334 सूत्रेण किं भवति? विसर्गस्य स्थाने सकारादेशः भवति। अतः एव अत्र पश्यतु, रूपद्वयमस्ति। उदाहरणं पश्यतु। रामः पश्येते किं भवति? 8336 द्वारा विसर्गस्य स्थाने विसर्गादेशः विकल्पेन भवति। किमर्थं? शर् अस्ति, परः शर् वर्णः अस्ति। न चेत् किं भवति? अथवा ऑप्शनली अथवा किं भवति? रामः प्लस शेते अत्र विसर्गस्य स्थाने 8334 सूत्रेण रामश्येते इति अन्यरूपं भवति। अवगच्छन्ति? जी। रामश्येते इति न आगच्छति वा जी? वदतु। रामशकारः किल? तथा न आगच्छति वा जी? रामश्येते इति परसूत्रमस्ति 84। तत्पर्यन्तं दृष्टं, इदानीं न अस्माभिः न दृष्टं, पश्यामः। सकारस्य स्थाने शकार। अत्र राम, कृपया अत्र एतत् ज्ञातव्यं, रामश्येते इति एतत्तु न सम्पूर्णम्। अनन्तरं सूत्रमस्ति, तस्यापि प्रयोगं कृत्वा एव रामश्येते इति वक्तव्यम्। इदानीं सूत्रस्य 8334 सूत्रेण एतत् रूपं सिद्ध्यति। अनन्तरमस्ति सूत्रमस्ति 84 पादौ अस्ति, तत्र सूत्रमस्ति, तस्यापि प्रयोगं कृत्वा एव पूर्णं भवति किल? अवगच्छति? सकारस्य स्थाने शकारादेशः भवति, आदेशं कृत्वा रामश्येते इति भवति। तदेव श्रुत्वसन्धिः भवति। श्रुत्वसन्धिः। You cannot leave it here halfway. This is not complete. Okay. Till the end of the Tripadi, 84 last sutra you have to apply. Then only it is complete. You have to come out of Ashtadhyayi. Last chapter of the Ashtadhyayi, that is last section 84, up to that you have to apply. You cannot halfway and say, and no, go away. No, that is not complete. Right? Yes. Then Anandaram Pashyatu अत्र एकं वार्तिकम् अस्ति। वाशरी 8336 सूत्रे एकं वार्तिकमपि अस्ति। कर् परे शरी। कृपया वदतु अत्र कर् परे शरी अत्र किं विशेषणं, किं विशेष्यमिति? कर् परे शरी। जी, कर् परे शरी इति विशेषणं जी। किं वदतु? परेशरी इति विशेषणं। कर्परेशरी, कर्परे विशेषणं, शरी विशेष्य किल? आम् जी। सूत्रार्थः किं? वार्तिकस्य अर्थः किं वदतु? कर्परेशरी वा विसर्गलोपः इत्युक्ते किं? विकल्पेन कर्परे शरी अस्ति चेत् विसर्गस्य लोपः भवति इति विकल्पेन। विसर्गस्य लोपः भवति विकल्पेन यदि कर्परे शरी। विसर्गात् परं शर् वर्णः अस्ति चेत्, शरः परं खर् अस्ति चेत् किल? विसर्गात् परं शर् वर्णः अस्ति, शरः परः खर् वर्णः अस्ति चेत् किं भवति? विसर्गस्य लोपः भवति विकल्पेन। विकल्पेन। यदि लोपः न भवति चेत्, यदि लोपः न भवति चेत् किं भवति? विकल्पः अस्ति किल? 36 सूत्रं किं वदति?
वाशरी इत्युक्ते किम्? विसर्गस्य स्थाने सकारादेशः भवति। विसर्गस्य स्थाने विसर्गादेशः भवति अथवा सकारादेशः भवति, तदेव उक्तं किल 86। आं जि। अतः विसर्ग अतः अत्र रूपत्रयम् अस्ति। वाशरी इति शर्परे विसर्गस्य विसर्जनीय आदेशः भवति एकं रूपम्, अन्यरूपं विसर्गस्य स्थाने सकारादेशः रूप अन्यत् रूपम्, एकं रूपम् अपि अस्ति। विसर्गस्य किं भवति? लोपः भवति। वार्तिकेन किं भवति? विसर्गस्य अपि लोप इति रूपत्रयम् अस्ति। शर्परे विसर्जस्य विसर्जनीयस्य स्थाने विसर्गादेशः भवति एकं रूपं, द्वितीयरूपं तु विसर्गस्य स्थाने सकारादेशः भवति, तृतीयरूपं तु वार्तिकेन किं वदति? विसर्गस्य लोपः भवति इति किल। अतः त्रीणि रूपाणि सन्ति, पश्यतु। अतः विसर्गस्य स्थाने खर् परेशरि विकल्पेन लोपादेशः भवति इति। अत्र उदाहरणं पश्यतु। वृक्षः, स्थावरः। अत्र विसर्गात् परं किम् अस्ति? विसर्गात् परं किम् अस्ति? सकारः। सकारः तु शर् किल। शर् वर्णात् परं किम् अस्ति? खर् वर्णः अस्ति, तकारः अस्ति। अतः किं भवति? विसर्गस्य लोपः भवति विकल्पेन इति एकं रूपम्। विसर्गात् परं शर् अस्ति, तत्तु पूर्वसूत्रवती एव, वाशरी इति सूत्रवती एव। विसर्गस्य स्थाने सकारः आदेशः भवति विकल्पेन, न चेत् विसर्गस्य स्थाने विसर्गादेशः भवति इति त्रीणि रूपाणि भवन्ति। अंडरस्टैंड ऑल ऑफ यू? आं जी। यस। आं जी। सो कर् परे शर् त्रीणि रूपाणि, शर् परे कर् किं भवति? विसर्गस्य स्थाने विसर्गादेशः भवति, कोऽपि परिवर्तनं न भवति। ज्ञातव्यं तयोः भेदः। शर् परे कर् विसर्गस्य स्थाने विसर्गः, खर् परे शर् विसर्गस्य स्थाने विसर्गलोपः भवति अथवा विसर्गः एव भवति अथवा सकारः आदेशः भवति इति रूपत्रयम् अस्ति। ओके। अनन्तरं पश्यतु 83 अत्र पूर्वमेव उक्तम् 8315 करवसानयोः। यदि कर् वर्णः तत्र ख ख फ फ भवति चेत् किं भवति? कुप्वोः कफ्पौ च इति सूत्रेण विसर्गस्य स्थाने यदि ख ख भवति चेत् जिह्वामूलीयः भवति, प अथवा फ भवति चेत् उपद्मानीयः आदेशः भवति। तदेव उक्तम् 8337 सूत्रेण एतत् ज्ञातुं शक्यते। विसर्गस्य स्थाने अर्धविसर्गः उपद्मानीयः आदेशः भवति। कदा भवति? यदि पकारे पकारे वा फौ कफ्पौ च इति। विसर्गस्थाने अर्धविसर्गः जिह्वामूल्यः आदेशः भवति। कदा? ककारे अथवा ख कारे परे। च इति अत्र सूत्रे दत्तं, तत्कारणात् विसर्गः अपि भवितुं शक्यते अथवा उपद्मानीयः अथवा जिह्वामूल्यः अपि। तदेव तत्कारणेव अत्र चकारः अस्ति। चकारः अस्ति किल। चकारः इत्युक्ते किं? चकारः इत्युक्ते कुप्वो कप्पो च। चकारः अत्र समुच्चयार्थः चिन्तयामि। समुच्चयार्थः चकारः कुप्वो कप्पो च विसर्गस्य ककारे ककारे परे जिह्वामूल्यः विकल्पेन भवति। यदि न भवति चेत् किं भवति? जिह्वामूल्यः न भवति चेत् विसर्गः एव भवति। कथं भवति? केन सूत्रेण? करवसानयोः विसर्जनीयः इति सूत्रेण। ख ख तु कर् वर्णः किल। अतः करवसानयोः विसर्जनीयः इति सूत्रेण विसर्गस्य स्थाने विसर्ग एव भवति, आदेशः भवति। विसर्गः भवति एव, विसर्गः भवति अथवा विसर्गस्य स्थाने जिह्वामूल्यः इति आदेशः भवति। फ फ भवति चेत् उपद्मानीयः विकल्पेन भवति। न भवति चेत् विसर्गः एव तत्र भवति, तिष्ठति। अतः तदेव अत्र दत्तं। पश्यतु कृपया। रेपस्य स्थाने विसर्गादेशः भवति खरवसानः इति। करवसानयोः सूत्रेण विसर्गादेशः भवति रेपस्य स्थाने।
अनन्तरं यदि परवर्णः प फ अस्ति चेत् रेपस्य स्थाने उपध्मानः भवति 8336 सूत्रेण। आम् जि 8333 सूत्रेण यदि परवर्णः ख अथवा ख अस्ति चेत् विसर्गस्य स्थाने जुक्वामूल्यः आदेशः भवति। 8337 पश्यतु अत्र 8337 कुप्वो कफ्पो च अत्र अर्धविसर्ग कथं दत्तम् इति अर्धविसर्गस्य आदेशः भवति। अनन्तरं पश्यतु अनन्तरम् अत्र ह्रस्वकारात् एतदपि वयं पूर्वं दृष्टमेव अतोरो अप्लुतात् अप्लुते अतः रोः अति उत् कुत्र अस्ति सूत्रम् एतत् सूत्रं 61113 कुत्र अस्ति 61113 सपादसप्ताध्यायम् अस्ति। सूत्रार्थं किं वदतु अतः रोः अति उत् सूत्रार्थं किम् अति उत् इति अनुवृत्तिरूपेण आगच्छति अत्र पश्यतु सूत्रपाठं दर्शयामि 6th chapter 6th अध्याये प्रथमपादे एव अस्ति सूत्रम् एकनिमिषं 61113 तोरो अप्लुतात् अप्लुते अतः अस्ति रोः अस्ति अनन्तरं किम् अस्ति अत्र एङ्गपदान्तात् अति इति 61109 सूत्रात् अति इति पदमपि अनुवृत्तिरूपेण आगच्छति। ऋतः उत् इति सूत्रेण 6111 सूत्रात् उत् अपि आदेशरूपेण आगच्छति। अतः रोः उत् अति इति 4 पदानि सन्ति। इदानीं वदतु सूत्रार्थः किम् इति। अतः इत्युक्ते किम् अतः पूर्ववर्णः यदि ह्रस्वकारः चेत् परवर्णः अपि ह्रस्वकारः चेत् रोः स्थाने कस्य आदेशः भवति। रोः इत्युक्ते किम् विसर्गः रोः इत्युक्ते रु रु एव विसर्गः। कुत्र रु जन्म भवति रुङ्तः रु इति रु कदा भवति रु जन्म सकारतः रु जन्म भवति किल कस्मिन् सूत्रे दत्तमत्र सकारस्य स्थाने रुः आदेशः भवति इति कस्मात् सूत्रात् जन्म भवति 8-66 किल 8-66 त्रिपादौ वर्तमानस्य सूत्रानुद्वारेण पदान्ते स्थितस्य सकारस्य रु आदेशः भवति किल पूर्वं 8-66 दृष्टमेव सकारस्य स्थाने एव रु आदेशः भवति। In the place of sakara only ru comes and that replace that adesha that sutram it is in tripadi. There are no sutram in sapada saptadhyayi which tells that ru comes in the place of sakara. There is no. So ru has taken janma later. It is the tripadi and the changes happening to ru is given in the sapada saptadhyayi. Now, what will we do? After the application of the sutram in tripadi, that is ru, then you have to come to sapada saptadhyayi. This is the exception. Previously, what we said, parasutrasya karyam purvasutra drishtya na vartate iti. Kintu atra 8-66 इति परसूत्रम् अस्ति 61113 पूर्वसूत्रम् अस्ति परसूत्रस्य कार्यं पूर्वसूत्रदृष्ट्या वर्तते एव
Understand? Yes, ji. आम जी Why? Because this sutram is there. It's because Panini Magarishina etat sutram tu sapada saptadhyayam eva Vartate. वर्तते तत् कारणात् एव तत्र तस्य प्रयोगं करणीयमेव न चेत् किमर्थं सूत्रं रचितं पाणिनिमहर्षिणा दत्तं सपादसप्ताध्यायः तत् कारणात् सूत्रस्य प्रसक्तिः भवति एव तदेव मया अत्र लिखितम् अपवादं वर्जयित्वा बेरिंग एक्सेप्शन्स अधोदत्तानि सूत्राणि क्रमेण प्रयोक्तव्यानि इति अंडरस्टैंड आम जी. therefore रोगो स्थाने उत् आदेशः भवति कदा भवति यदि पूर्ववर्णः ह्रस्वकारः चेत् परवर्णः अपि ह्रस्वकारः चेत् रोगस्थाने उत् आदेशः भवति ह्रस्वकारात् परस्य रेपस्य स्थाने इत्युक्ते रु ह्रस्वकारे परे उकारादेशः भवति उकारादेशं कृत्वा पुनः किं भवति आ प्लस् गुणसन्धिः भवति अथवा अनन्तरं पूर्वरूपम् अपि च भवति पश्यतु अतः प्रसतः अतः किं भवति अत्र विसर्गः अस्ति किल तत्तु रु एव रु इत्युक्ते रेपस्य स्थाने उकारः आदेशः भवति अनन्तरम् आ प्लस् ओ भवति अनन्तरं पूर्वरूपसन्धि अतोतः इति भवति 61113 अनन्तरं हशिच इति सूत्रमपि अस्ति 61114 तत् सूत्रं वदति यदि रोगो पूर्वं ह्रस्वकारः अस्ति अनन्तरं हश् अशीति पदस्य का विभक्तिः सप्तमी विभक्ति यदि अश् वर्णे परे किं भवति रोगोस्थाने उकारादेशः भवति अतो अतः प्लस् गतः अतो गतः इति भवति तदेव अत्र लिखितं ह्रस्वकारात् परस्य रेपस्य स्थाने अशि परे उकारादेशः भवति उकारादेशं कृत्वा किं भवति गुणादेशः भवति गुणादेशः कदा भवति अवर्णात् अचि परे गुणादेशः भवति इति अनन्तरं ह्रस्व अकारात् परस्य ह्रस्व अकारात् परस्य ह्रस्व अकारः पूर्वम् अस्ति चेत् परः रेपः अस्ति चेत् ह्रस्व अकारं योजयित्वा यदि कोऽपि वर्णः आगच्छति चेत् किं भवति यकारादेशः भवति कथं भवति कस्मिन् केन सूत्रेण 8317 इदानीम् अत्र त्रिपादौ एव वर्तते भो भगो अगो अपूर्वस्य भो भगो अगो इति संबोधना भो राम भो कृष्ण इति भो भगो अगो तान् वर्जयित्वा पश्यतु अपूर्वस्य तदेव अत्र आवश्यकम् अपूर्वस्य इत्युक्ते अवर्णपूर्वस्य यदि अवर्णः पूर्वमस्ति चेत् अशिवर्णः परः अस्ति चेत् अत्र यकार कुत्र कस्मिन् स्थाने विसर्गस्य स्थाने रोगस्थाने कृपया पश्यतु सूत्रपाठं रोगो इति अनुवृत्तिः कस्मात् सूत्र आगच्छति इति 8317 पश्यतु भो भगो अत्र 8317 पश्यति वा भो भगो केवलम् अपूर्वस्य एव अत्र पश्यामः भो भगो इति किमपि नास्ति तत्तु सम्बोधनम् एव भो भगो इति अपूर्वस्य इत्युक्ते अवर्णपूर्वस्य अशि परे यकार आदेशः भवति यो अशि यः अशि अत्रापि सन्धि विच्छेदं कृत्वा ज्ञातव्यं यः प्लस् अशि योषि पूर्वसूत्रसन्धिः अभवत् यः इत्युक्ते तदेव आदेशः कस्मिन् स्थाने भवति रोगो कुत्र अस्ति अस्मिन् सूत्रे नास्ति पूर्वतनसूत्रेण अत्र अनुवृत्तिरूपेण आगच्छति रोगो स्थाने अशि परे यदि पूर्ववर्णः चेत् यकारः आदेशः भवति पश्यतु यकारादेशः कृत्वा रामः प्लस् आगच्छति अत्र विसर्गः तु कस्मिन् स्थाने आगच्छति पूर्वं रोगस्थाने रोग इत्युक्ते रु तस्य स्थाने यकारः आदेशः भवति आदेशं कृत्वा रामया आगच्छति इति रूपम् इदानीं पश्यतु राम इति कुत्र अस्ति पदान्ते अस्ति पदान्ते सितस्य यकारस्य अथवा वकारस्य यदि पूर्ववर्णः अवर्णः चेत्
अशि परे किम् उक्तं यकारस्य विकल्पेन किं भवति लोपः भवति किल अयादिसन्धौ दृष्टम् आं जी अदर्शनं भवति जी अदर्शनं भवति कृपया एतत् लोपः ज्ञातव्यं शाकल्यस्य लोपः शाकल्यस्य इति सूत्रानुसारम् अदर्शनं भवति यकार अदर्शनं वकार पश्यतु लोपः शाकल्यस्य इति अच् सन्धौ एव दृष्टम् अवर्णपूर्वस्य पदान्ते स्थितस्य यकारस्य वकारस्य च लोपः भवति विकल्पेन कदा भवति अशि परे किल E3:19 अत्र एव दत्तम् E3:19 तस्य प्रसक्तिः भवति अत्र विकल्पेन लोपः शाकल्यस्य सूत्रानुद्वारा यकारस्य लोपं कृत्वा अत्र यकारस्य किं भवति अदर्शनं भवति अदर्शनं भूत्वा पुनः सन्धिकार्यं भवति वा न भवति जी न भवति जी किमर्थं न भवति तत्र यकारः अस्ति एव किन्तु अदर्शनरूपेण अस्ति यदि यकारः नास्ति चेत् सन्धि भवति वा न भवति जी यदि यकारः नास्ति चेत् यकारः नास्ति चेत् सन्धि भवति जी केन सूत्रेण भवति सवर्ण दीर्घसन्धि सवर्णदीर्घसन्धि कुत्र अस्ति अतः सवर्णे दीर्घः जी तद् त्रिपादौ न भवति पूर्वतनसूत्रम् अप्लै कर्तुं न शक्नुमः यस् अकस्सवने दीर्घः सूत्रं तु सपादसप्ताध्याय्यां वर्तते तत् सूत्रानुदृष्ट्या E3:19 सूत्रस्य कार्यं न दृश्यते एव अतः अत्र यकारः किं यकारः तु लोपः यकारः तु किम् अभवत् लोपः अभवत् किल आं जी यकारस्य लोपः अभवत् अतः यकारस्य लोपं कृत्वा सवर्णदीर्घसन्धि अत्र कथं प्रयोक्तुं शक्यते न तस्य प्रसक्तिः न भवति किमर्थं तत्तु सपादसप्ताध्याय्यां वर्तते तत् सूत्रानुदृष्ट्या अत्र किमस्ति यकारः अस्ति एव यकारः न रेपः अस्ति एव रु अस्ति एव अत्र किमस्ति न यकारः यकारः तु E3:17 सूत्रेण एव यकारस्य जन्मः भवति किल पूर्वसूत्रम् E3:17 अत्र न यकारः सप्ताध्याय्यां वर्तमानस्य अकस्सवर्ण दीर्घः इति सूत्रानुदृष्ट्या अत्र किमस्ति रामै आगच्छति अत्र तु एकनिमिषं किमस्ति सकारः एव अस्ति अत्र तु सकारः अत्र तु पदान्त सकारः एव अस्ति अत्र तु सकारः एव अस्ति 6109 6101 अकस्सवर्ण दीर्घसूत्रेण दृष्ट्या अत्र सकारः एव अस्ति सकारस्य एव त्रिपादौ वर्तमानानां सूत्राणां अप्लिकेशन् कृत्वा सकारस्य स्थाने रु आदेशः भवति अनन्तरं रु स्थाने किम् आदेशः भवति E3:17 सूत्रानुद्वारेण यकारः आदेशः भवति अत्र यकारः अस्ति अतः अकस्सवने दीर्घः इति सूत्रानुदृष्ट्या अत्र किमस्ति सकारः अस्ति तत्कारणात् पुनः सन्धिः न अभवत् न करणीयं सन्धिः न करणीयः अकस्सवने दीर्घसूत्रेण दृष्ट्या अत्र सकारः एव अस्ति किन्तु अत्र किमस्ति यकारः अस्ति यकारः तु लोपः अभवत् अतः पुनः सन्धिकार्यं न करणीयम् अवगच्छति आं जी अत्र लिखामि पश्यतु सम्पूर्णतया लिखामि उदाहरणं रामः अस्ति रामः तु सकारः राम प्लस् सु प्रत्यय सुबन्तप्रत्ययं योजयित्वा रामस् इति आगच्छति अत्र रामस्य एव अस्ति अनन्तरं सकारस्य स्थाने कस्य आदेशः भवति रु इति
केन सूत्रेण कस्य सूत्रस्य प्रसक्तिः भूत्वा प्रसक्तिं भूत्वा आगच्छति 8-66 सूत्रेण अत्र सकारस्य स्थाने रु आदेशः भवति अनन्तरं किं भवति रोगो स्थाने पूर्ववर्णः अवर्णः परवर्णः तु अश्वर्णः अतः 8-3-15 सूत्रानुद्वयेन तत्र कस्य आदेशः भवति यकारस्य आदेशः भवति अनन्तरं यकारस्य किम् अभवत् 8-3-19 लोपशाकल्यस्य इति सूत्रेण यकारस्य लोपः अभवत् यकारः अस्ति तत्र लोपः अभवत् विकल्पेन यकारस्य लोपः अभवत् 8-3-19 इदानीं 8-3-19 सूत्रेण यत् कार्यम् अत्र सिद्ध्यति तत् कार्यं 61101 अकस्सवर्ण दीर्घ इति सूत्र दृष्ट्या न वर्तते एव अकस्सवर्ण दीर्घ इति सूत्र दृष्ट्या किं वर्तते तत्र तस्मिन् स्थाने रु एव सकारः एव पूर्वं किम् अस्ति सकारः एव वर्तते अकस्सवर्ण दीर्घः इति सूत्रदृष्ट्या अत्र सकारः एव अस्ति सकारः कुत्र अस्ति पूर्वमेव अस्ति तदेव अस्ति तत्कारणात् पुनः सन्धिकार्यं न भवति अवगच्छति आं जी अंडरस्टैंड अकस्सवने दीर्घः which is in sapada saptadhyayi cannot do sandhi karyam it doesn't see it as a plus a why because here what is there here sakara is there it will see sakara it will continue to see sakara because it cannot see the karyam of the succeeding sutra here succeeding sutras are 8-66 succeeding sutra by which ru has come 8-3-15 succeeding sutra by which yakara has come and that yakara has become lopa because it has become lopa it doesn't mean here nothing is there with regard to 61101 akassavane dirgha it will continue to see sakara being there therefore sakara if it is there then again you come here ramas plus agachati rama agachati I have to do in the cycle you cannot do sandhi that's what it means you cannot do sandhi karyam understand yes ji clear to all of you yes others Kausalya ji and Shambhavi ji just say yes understand or no so if I ask in the exam akassavane dirgha iti sutra drishtya kasya varnasya atra darshanam bhavati iti पृच्छति चेत् लेखनीयं सकारः एव अस्ति तत्कारणात् पुनः सन्धिकार्यं न भवति इति अंडरस्टैंड आं जी yes please note that यदि इच्छति चेत् अहं लिखामि अत्र अकस्सवने अकः सूत्रसंज्ञा का अकस्सवने दीर्घः सूत्र संख्या 61113 I think 101 क्षम्यतां जी अकस्सवने दीर्घ इति सपाद सप्ताध्याय्यां वर्तमान सूत्रानु दृष्ट्या सपाद सप्तमतम सूत्रानुदृष्ट्या सकारः एव अस्ति अतः सवर्ण अतः दीर्घादेशः न भवति इत्युक्ते
इत्युक्ते सवर्ण दीर्घ संदेहे सवर्ण दीर्घ संदेहे प्रसक्तिः न भवति। Okay, understand this sentence? आम जी। अकस्सवर्णे दीर्घः इति सपादसप्ताध्यायां वर्तमानसूत्रानुदृष्ट्या सकारः एव अस्ति। कस्मिन् स्थाने यकारस्य लोप यकारस्य सकार एव अस्ति। कुत्र? लोप यकार स्थाने, तस्मिन् स्थाने यकारः एव अस्ति। अतः दीर्घ आदेशः न भवति। इत्युक्ते सवर्ण दीर्घ संदेहे प्रसक्तिः न भवति। That's what we say. So the sutras have to be applied in sequence. The result of the succeeding sutras not visible to the preceding sutras. Parasutrasya कार्याणि पूर्व सूत्राणो दृष्ट्या न वर्तते एव, न वर्तन्ते एव इति पूर्वत्र सिद्धम्। 8, 2, 1. ओके, अनन्तरं पश्यतु। दीर्घ अकारात् परस्य, कस्मात् परस्य? रेपस्य। दीर्घ अकार पूर्ववर्णः अस्ति चेत्, यदि दीर्घ अकारः पूर्व अस्ति चेत् परवर्णः अशि अस्ति चेत् किं भवति? यकारः आदेशः भवति। कथं भवति? केन सूत्रेण? भो भगो अपूर्वस्य। अत्र अपूर्वस्य अस्ति किल? अपूर्वस्य इत्युक्ते किम्? अवर्ण पूर्वस्य। पूर्ववर्णः यदि अवर्णः ह्रस्वः अथवा दीर्घः चेत्, परवर्णः अश्वर्णः चेत्। यदि पूर्ववर्णः ह्रस्वकारः, परवर्णः ह्रस्वकारः चेत् रोगस्थाने उ आदेशः भवति। तत्कारणात् एव अत्र मया लिखितं दीर्घ अकारात् परस्य। यदि पूर्ववर्णः दीर्घ अकारः चेत् परवर्णः अशि चेत् किं भवति? तस्मिन् स्थाने यकारस्य आदेशः भवति। पश्यतु, बालकाः रु, तत्र रु इति तस्मिन् स्थाने यकारस्य आदेशः भवति। यकारस्य लोपः शाकल्यस्य इति सूत्रानुद्वारेण लोपं कृत्वा विकल्पेन बालक आगच्छति। अत्रापि पुनः सन्धिकार्यं कर्तुं न शक्यते। किमर्थम्? अकस्मात् दीर्घ इति पूर्वमेव अस्ति सपादसप्ताध्यायः। तत्कारणात् 8319 सूत्रस्य कार्यं न दृश्यते एव। तत्कारणात्। अंडरस्टैंड? आम जी। Yes. This is a quick revision. We don't have time. I just go through that. अनन्तरं हलि सर्वेषाम्। अत्र पश्यतु, यदि परवर्णः हल् कान्सोनेंट अस्ति चेत् यकारस्य अवश्यं लोपः भवति, विकल्पः नास्ति। दीर्घ अकारः पूर्वः अस्ति चेत् रु एपस्य अशि परे, अशि इत्युक्ते किं? सॉफ्ट कान्सोनेंट, मृदुव्यञ्जनानि। किं भवति? आदेश यकारस्य अवश्यं लोपः भवति, लोपः अवश्यं भवति। यथा बालकाः गच्छन्ति, बालका गच्छन्ति इति ज्ञातव्यम्। एतत्पर्यन्तम् एतत् सूत्रपर्यन्तम् अस्माभिः दृष्टं। नाउ इदानीं नूतनसूत्रं पश्यामः। We will take a break for 10 minutes. Welcome. अस्तु जी, अस्तु जी। You have any doubts? जी, could you please scroll up once? Up? Yes, जी, up. Yes. Where? Which one? In the place where you wrote Akassavarane Dirghaha 61101, it is Sapada Sapta. Yes, जी. So we will take a break. I'll come and 10 minutes. I'll come. अस्तु जी, धन्यवादः। धन्यवादः। ओम पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते।
ओम शांति शांति शांति। हरि ओम श्री गुरुभ्यो नमः। हरि ओम। धन्यवादः। प्लीज डिस्कस द धन्यवादः जी। श्योर जी। ओके निश्चयेन जी। ओके। धन्यवादः। धन्यवादः जी। धन्यवादः जी। धन्यवादः।